इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना मालदीव्स देशस्य राष्ट्रपतिना सह द्विपाक्षिकवार्तालापो विहितः। नूतननेतृत्वे प्रथमयात्रायाः केन्द्रबिन्दुः द्विपाक्षिकसम्बन्धानां सुदृढीकरणं वर्तते। विपक्षस्य विरोधकारणात् लोकसभा राज्यसभयोः अद्यतनं कार्याचरणं स्थगितम्। अनेकविषयेषु संसदीयप्रक्रियाश्च बाधिताः जाताः। राजस्थानस्य झालावाड़ मण्डले विद्यालयभवनस्य पतनकारणात् 7 छात्राः मृताः। थाईलैंड कम्बोडिया देशयोः संघर्षेषु मृतानां संख्या 14 अभवत्। भारतीयदूतावासः पर्यटकानां कृते यात्रानिर्देशान् परामृष्टवान्। अपि च इस्तांबुल नगरे परमाणुवार्तायाः प्राक् ईरानदेशः यूरेनियम संवर्धनस्य स्वमतं सबलं प्रत्यपादयत्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी द्विराष्ट्रयात्रायाः द्वितीये चरणे मालदीव्स देशस्य मालेनगरं प्राप्तवान्। इयं प्रधानमन्त्रिणः मालदीव्स देशस्य तृतीया यात्रा अस्ति तथा च डॉ मोहम्मद मुइज़्ज़ू इत्यस्य आध्यक्ष्ये प्रथमा यात्रा। मालदीव्स देशस्य राष्ट्रपतिः डॉ मोहम्मद मुइज़्ज़ू इत्येषः विमानस्थानके प्रधानमन्त्रिणः विशिष्टेन भावेन स्वागतं कृतवान्। प्रधानमन्त्री अवदत् यत् राष्ट्रपतेः एतेन भावेन सः गभीरतया स्पृष्टो अस्तीति। सः अवदत् यत् भारत मालदीव्स मैत्री आगामि कालेन प्रगत्याः नूतनानि औन्नत्यानि साधयिष्यतीति। आकाशवाण्या सह संवादे मालदीव्स देशे भारतस्य उच्चायुक्तः जी बालसुब्रमण्यम् अवदत् यत् गतवर्षे राष्ट्रपतेः मोइज़ू इत्यस्य भारतयात्रायाः समये मालदीव्स देशे रूपे कार्ड उद्घाटितमासीत्। सः सूचितवान् यत् मालदीव्स देशे यूपीआई इत्यस्य सञ्चालनविषये अपि उभयपक्षौ गभीरं वार्तालापं कुर्वन्तौ स्तः। पूर्वं प्रधानमन्त्री मोदी ह्यः लण्डन नगरे यूके देशस्य समकक्षीयेण कीर स्टार्मर इत्यनेन सह वार्तालापम् अकरोत्। उभयोः नेत्रोः मध्ये परस्परहितस्य क्षेत्रीय वैश्विकविषयेषु च चर्चा अभवत्। भारत यूके देशौ अपि ऐतिहासिक मुक्तव्यापारसमन्वये FTA इत्यस्मिन् हस्ताक्षरं कृतवन्तौ, येन द्विपाक्षिकव्यापारस्य निवेशस्य वृत्तेः च सर्जने वृद्धिः भविष्यतीति अपेक्षते। बिहारे विशेषगहन संशोधनेत्यादि विविध विषयान् अधिकृत्य विपक्षस्य निरन्तरं विरोधकारणात् लोकसभायाः राज्यसभायाश्च अद्यतनं कार्याचरणं स्थगितम्। लोकसभायां कारगिल विजय दिवसस्य पूर्वसन्ध्यायां कारगिलवीरेभ्यः श्रद्धाञ्जलिसमर्पणानन्तरं विपक्षस्य सदस्याः सदनकार्यजातं बाधितवन्तः। इमे नेतारः प्रमुखेषु विषयेषु चर्चां याचितवन्तः। अध्यक्षः ओम बिर्लावर्यः तान् शिष्टाचारं धारयितुं प्रार्थयत्, परन्तु विरोधः अन्ववर्तत। प्रथमतया अपराह्णे 2 वादनपर्यन्तं कार्यजातं स्थगितं, ततश्च दिनपर्यन्तमेव कार्यजातं स्थगितं। केन्द्रीय विधिमन्त्री अर्जुनराम मेघवालः गोवा ST प्रतिनिधित्वविधेयकम् उपस्थापयितुम् अचिनोत्, परन्तु प्रचाल्यमानैः घोषैः विधेयकोपस्थापनं बाधितम् अभवत्। राज्यसभायामपि एतादृशी एव अराजकता आसीत्। कमल हसन इत्यनेन सह नवनिर्वाचितसदस्याः प्रातःकालिकसत्रे शपथवचनं स्वीकृतवन्तः। उपसभापतिः हरिवंशः 28 स्थगनसूचनाः निराकृतवान्। सदस्यान् संसदीयमानदण्डानां सम्मानं कर्तुं च प्रार्थितवान्। कृषकाणां कल्याणविषये प्रश्नानाम् उत्तरं दातुं केन्द्रीयमन्त्रिणः शिवराज सिंह चौहानवर्यस्य प्रयासः अपि बाधितः अभवत्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज़ ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। गुजरात राज्ये अद्य राजकोट नगरे आयोजिते कार्यक्रमे नागरिकत्व संशोधन अधिनियमस्य अन्तर्गतं 85,100 जनाः भारतीय नागरिकतां प्राप्तवन्तः। गृहराज्यमन्त्री हर्ष सांघवी पाकिस्तानदेशात् विस्थापितेभ्यः
कच्छ, मोरबी, राजकोट इत्येतेषु मण्डलेषु निवसद्भ्यः जनेभ्यः नागरिकतायाः प्रमाणपत्रं दत्तवान्। मन्त्रिणा नवनागरिकताप्राप्तान् सर्वकारस्य पूर्णसमर्थनस्य आश्वासनं दत्तम्। राजस्थानस्य झालावाड़ मण्डलस्य मनोहर थाना विधानसभा क्षेत्रस्य एकस्मिन् ग्रामे विद्यालयभवनस्य पतनेन 7 छात्राः मृताः, 20तोऽधिकाः च व्रणिताः अभवन्। पिप्लोडी नगरस्य सर्वकारीय प्राथमिक विद्यालये एषा घटना अभवत्। झालावाड़ जनपदस्य आरक्षक अधीक्षकः अमितकुमारः आकाशवाणीं प्रति अवदत् यत् 10 गभीररूपेण व्रणिताः बालकाः उपचारार्थं झालावाड़ वैद्यकीय महाविद्यालयं प्रति निर्दिष्टाः सन्ति। रक्षामन्त्रालयेन भारतीय नौसेनायै 200 कोटिरूप्यकाणां वायुरक्षा अग्निनियन्त्रण राडार इत्येतेषां क्रयणार्थं भारत इलेक्ट्रॉनिक्स लिमिटेड इत्यनेन सह अनुबन्धः हस्ताक्षरितः। रक्षामन्त्रालयानुसारम् एतानि युद्धविमानानि शत्रुड्रोन्स् इत्यादयः वायुवाहितविभीषिकाः अन्वेष्टुं समर्थानि भविष्यन्ति। एतद्धि वायुरक्षा विभागानाम् आधुनिकीकरणे महत्वपूर्णं सोपानं निर्दिशति तथा च भारतीयसेनायाः परिचालनसज्जतां वर्धापयिष्यति। नवदेहलीनगरे रक्षासचिवस्य राजेशकुमारसिंहस्य उपस्थितौ रक्षामन्त्रालयस्य तथा च VEL इत्यस्य च वरिष्ठैः अधिकारिभिः अनुबन्धस्य हस्ताक्षरविनिमयः कृतः। केन्द्रीय कृषि कृषक कल्याण मंत्री शिवराज सिंह चौहानः अवदत् यत् प्रथमवारं 200तोऽधिकानां वैज्ञानिकानां दलेन विकसित कृषि संकल्प अभियानस्यान्तर्गतं 900अधिक700तः अधिकानां ग्रामाणां यात्रा कृता। राज्यसभायाम् एकस्य प्रश्नस्य प्रत्युत्तरे श्री चौहानः अवदत् यत् वैज्ञानिकाः प्रत्येकं ग्रामस्य कृषिवायुगुणवत्तायाः च विषये विस्तृतसूचनाः संगृहीतवन्तः इति। विकसित कृषि संकल्प अभियान हमारे हजारों वैज्ञानिक गांव में गए, 60,900 से ज्यादा गांव में हमारे वैज्ञानिक गए और वो खाली हाथ नहीं गए। उस गांव की एग्रो क्लाइमेटिक कंडीशंस क्या है और उस कंडीशंस में गांव में जो माटी है उसमें पोषक तत्व कौन से हैं उनको ध्यान में रखते हुए वहाँ कौन सी फसल उगाई जाए, कौन से बीज उपयुक्त रहेंगे, ये जानकारी लेके गए। अद्य बिहार राज्य विधानमण्डलस्य मानसून सत्रस्य समापनम् अभवत्। राज्ये निर्वाचकसूच्यां विशेष गहन संशोधन विषये उभयसदनयोः 5 दिवसीये सत्रे निरन्तरं व्यवधानं कोलाहलश्च अभवत्। RJD, कांग्रेस, CPI, ML इत्यादीनां विपक्षदलानां निरन्तरं विरोधैः सत्रमिदम् अस्तव्यस्तम् अभवत्। विपक्षी दलनेतारः विशेष गहन संशोधन प्रक्रियायाः प्रबलतया विरोधम् अकुर्वन्। एतत् 17तमस्य बिहार विधानसभायाः अन्तिमं सत्रम् आसीत्, यतः अस्मिन् वर्षे अक्टोबर-नवेम्बर मासयोः राज्ये निर्वाचनं भविष्यति। थाईलैंड कम्बोडिया सीमायाः समीपेषु सैन्ययुद्धेषु थाय देशस्य 14 नागरिकाः मृताः, अन्ये च 46 जनाः व्रणिताः इति अद्य अधिकारिणः अवदन्। बुधवासरे भूमिद्रोही विस्फोटनस्य अनन्तरम् एषा हिंसा अभवत्, यस्मिन् 5 थाईलैंड सैनिकाः व्रणिताः अभवन्। इयं घटना कूटनीतिकं परिणामम् उदपादयत्। उभयदेशौ राजदूतान् निष्कासितवन्तौ। तस्य प्रतिक्रियारूपेण थाईलैंड देशस्य भारतीय दूतावासः गुरुवासरे यात्रापरामर्शम् अददात्। भारतीय पर्यटकान् विशेषतः सीमाया समीपस्थेषु क्षेत्रेषु सावधानम् आचरितुम् आग्रहम् अकरोत्। शुक्रवासरे इस्तांबुल नगरे यूरोपीय देशैः सह नवीकृत परमाणुवार्तायाः प्राक् ईरान देशस्य विदेशमन्त्री सैयद अब्बास अराघची इत्येषः यूरेनियम संवर्धनस्य विषये ईरान देशस्य प्रतिबद्धतां पुनः दृढीकृतवान्। अर्ध आधिकारिकस्य तस्नीम न्यूज एजेंसी इत्यस्यानुसारं तेहरान नगरे भाषमाणः अराघची इत्ययम् अन्ताराष्ट्रिय विधिना ईरानस्य शान्तियुत परमाणु ऊर्जायाः अधिकारं प्रतिपादयत्। अन्ते क्रीडावार्तायां क्रिकेट क्रीडायां भोजनावकाशपर्यन्तं क्रीडता इंग्लैंड देशः क्रीडकद्वयस्य हानौ 32 धावनाङ्कान् समर्जयत्। 32 धावनाङ्कान् समर्जयत्। मैञ्चेस्टर नगरस्य ओल्ड ट्राफोर्ड नगरे एंडरसन तेंडुलकर ट्रोफीति चतुर्थ निकषस्पर्धायाः तृतीयदिने भारतं विरुध्य पर्यायस्य इदं प्राप्तविवरणं वर्तते इति